ओम श्री गणेशाय नमः। अथ श्री गणेशमानस पूजा स्तोत्र। वात्सल्य भाजन मगाधिपकन्यकाया मात्सर्य शून्य हृदयैर्भुवि भावनीयं प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानस सरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञ पार्श्वं सान्द्रे भवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस्तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटतानि दानं वैराग्यमेव सुतरामुपलम्भयन मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः
कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रे भवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस्तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटतानि दानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया
मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजात विनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रे भवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस्तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्र आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्मभयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजात विनिपातनलब्धवर्ण
मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रे भवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस्तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्मभयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश
सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानस सरोरुहंस विकास लीलाविशेष चतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञ पार्श्व सान्द्रे भवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस्तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्र आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानस सरोरुहंस विकास
लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रे भवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस् तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिविहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनंद निर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पक सरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगंध भरितान् शिवसूनवेते आज्जल्पुतामल सुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीय दीपं चोस्यैश्च भक्ष्य निवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्र आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटतानि दानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजात विनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानस सरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं
सान्द्रे भवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवदिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस्तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रे भवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं
रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवदिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यास्तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्र आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः
पाद्यं तवाद्यवदिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस्तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्र आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजात विनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवदिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम
प्रत्योहवारण सुवारण वक्त्रतुभ्यं प्रत्याहृतैरखिल पुण्य सरिद्वराभ्यस् तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिविहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यविसिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्र आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजात विनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस्
तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजात विनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरिरान्तरालं रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यमनघर्मगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस् तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरविमन्त्रितैश्च
पुण्योदकैस्तव शिरः स्नपयाम्यजस्र आचूडमाचरणमप्यभिषिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफली कृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यमुदुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध भजामि तु कदा कृतकृत्यभावम् स्वामिनि ददाम्य गुरुगुग्गुलुचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायक दिव्यमन्त्र आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मा नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पे सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहांश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः।